5th श्लोक न चोर्ध्वं न चोर्ध्वं न चाधो न चाधो न चान्तर्न बाह्यं न चान्तर्न बाह्यं न मध्यं न मध्यं न तिर्यक् न तिर्यक् न पूर्वापरादिक् न पूर्वापरादिक् वियद्व्यापकत्वात् वियद्व्यापकत्वात् अखण्डैकरूपः अखण्डैकरूपः We'll join वियद्व्यापकत्वादखण्डैकरूपः वियद्व्यापकत्वादखण्डैकरूपः तदेकोऽवशिष्टः शिवः केवलोऽहम् तदेकोऽवशिष्टः शिवः केवलोऽहम् With tune न चोर्ध्वं न चाधो न चान्तर्न बाह्यं न चोर्ध्वं न चाधो न चान्तर्न बाह्यं न मध्यं न तिर्यं न पूर्वापरादिक् न मध्यं न तिर्यं न पूर्वापरादिक् वियद्व्यापकत्वादखण्डैकरूपः वियद्व्यापकत्वादखण्डैकरूपः तदेकोऽवशिष्टः शिवः केवलोऽहम् तदेकोऽवशिष्टः शिवः केवलोऽहम् फुल् श्लोक न चोर्ध्वं न चाधो न चान्तर्न बाह्यं न मध्यं न तिर्यं न पूर्वापरादिक् वियद्व्यापकत्वादखण्डैकरूपः तदेकोऽवशिष्टः शिवः केवलोऽहम् तदेकोऽवशिष्टः शिवः केवलोऽहम्